Oh अथ श्री विष्णुस्तुतिः नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणाराशे नमस्ते नन्दविक्रम गोविन्दाय सुरेशाय अच्युताय व्ययाय च ज्या। कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः अनन्तायादिबीजाय आद्यायाखिलरूपिणे यज्ञाय यज्ञपतये माधव वायमुराडये जलस्थाय स्थलस्थाय सर्वगायामलात्मने सत्यद्रूपाय सौम्याय नमः सर्वाघनाशिने नमः कालाय कलये कामितार्थप्रदाय च नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः विश्वेशाय विशालाय वेधसे विश्ववासिने सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः ऋषिकेशाय धैर्याय नमस् ते मोक्षदायिने पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते अग्रेसराय तूलाय आग्रेसरायात्मने नमः जनार्दनाय दैत्राय जितामित्राय जीविने वेदवेद्याय विश्वाय ज्ञानसिंहाय ते नमः ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने धुरन्धराय धुर्याय धराधाराय ते नमः नारायणाय i राक्षसानिकवैरिणे गुह्याय गुह्यपतये गुरवेगुणधारिणे कारुण्याय शरण्याय कान्तायामृतमूर्तये केशवाय नमस्तेस्तु नमो दामोदराय च सङ्कर्षणाय शर्वाय नमस्त्रैलोक्यपालिने भक्तप्रियाय हरये नमः सर्वार्तिनाशिने नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णो पाहि मां करुणाकर इति श्रीविष्णोस्तुतिः सम्पूर्णा ओ अथ श्री विष्णुस्तुतिः नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणाराशे नमस्ते नन्दविक्रम गोविन्दाय सुरेशाय अच्युताय व्ययाय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः अनन्तायादिबीजाय आद्यायाखिलरूपिणे यज्ञाय यज्ञपतये यग्या माधवाय मुडारये जलस्थाय स्थलस्थाय सर्वगायामलात्मने सच्चिद्रूपाय सौम्याय नमः सर्वाघनाशिने नमः कालाय कलये कामितार्थप्रदाय च नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः विश्वेशाय विशालाय वेधसे विश्ववासिने सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः हिशिकेशाय धैर्याय नमस्ते मोक्षदायिने पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते आग्रेसराय तूलाय आग्रेसरायात्मने नमः जनार्दनाय चैत्राय जितामित्राय जीविने वेदवेद्याय विश्वाय ज्ञानसिंहाय ते नमः ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने धुरन्धराय धुर्याय धराधाराय ते नमः नारायण no yo ्राक्षसाकवैरिणे गुह्याय गुह्यपतये गुरवेगुणधारिणे कारुण्याय शरण्याय कान्तायामृतमूर्तये केशवाय नमस्तेस्तु नमो दामोदराय च सङ्कर्षणाय शर्वाय नमस्त्रैलोक्यपालिने भक्तप्रियाय हरये नमः सर्वार्तिनाशिने नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णो पाहि मां करुणाकर इति श्री श्रीविष्णुस्तुतिः सम्पूर्णा ॐ अथ श्री श्रीविष्णुस्तुतिः नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणाराशे नमस्ते नन्दविक्रम गोविन्दाय सुरेशाय अच्युताया व्ययाय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे लोकस्थाय हृदिस्थाय अक्षरायात्मय नमः न्तायादिबीजाय आद्यायाखिलरूपिणे यज्ञाय यज्ञपतये यग्णा माधवाय मुरारये जलस्थाय स्थलस्थाय सर्वगायामलात्मने सच्चिद्रूपाय सौम्याय नमः सर्वाघनाशिने नमः कालाय कलये कामितार्थप्रदाय च नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः विश्वेशाय विशालाय वेधसे विश्ववासिनि े सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः ऋषिकेशाय धैर्याय नमस्ते मोक्षदायिने पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते अग्रेसराय तूलाय आग्रेसराय आत्मने नमः जनार्दनाय चैत्राय जितामित्राय जीविने वेदवेद्याय विश्वाय नारसिंहाय ते नमः ज्ञानाय ज्ञानरूपाय ज्ञानदाय याखिलात्मने धुरन्धराय धुर्याय धराधाराय ते नमः नारायणाय शर्वाय राक्षसादीकवैरिणे गुह्याय गुह्यपतये गुणधारिणे कारुण्याय शरण्याय कान्तायामृतमूर्तये केशवाय नमस्तेस्तु नमो दामोदराय च सङ्कर्षणाय शर्वाय नमस्त्रैलोक्यपालिने भक्तप्रियाय हरये नमः सर्वार्तिनाशिने नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णो पाहि मां करुणाकर इति श्रीविष्णोस्तुतिः सम्पूर्णा